ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्द्यञ्ज हिरण्येन सवितारथेन देवो जादिभुवनानि पश्यन् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि त्वाङ्गन्धर्वा अखडौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोघधे सोमो राजा विद्वान्यक्ष्मादमुच्यत। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि अक्षन्नमि मदन्दैर्भवप्रिया अधुघद हस्तोखद स्वभानवो बिभ्रानविष्ठयामदीजोजान् विन्द्रते हरि अक्षतां समर्पयामि अहिरिव भोगैः वर्जयति बाहुञ्जायाहेतिं परिबाधमानः हस्तग्नो विषमाभ्यजोनान् विद्वान् पुमान् पुमाग्गुसं परिपाद विश्वतः हरिद्रादि सकल सौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि ऋतुकालोद्भव पुष्पं समर्पयामि ओखधीः प्रतिमोदत्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजिद्वरीर्विरुधः पारैष्णवः ऋतुकालोद्भव पुष्पाणि समर्पयामि सायंकाले नैवेद्यः